श्री प्रयागराजाष्टकम सुरमुनिदिति जैन्द्रे सेव्यते योस्ततन्द्रै गुरुतरत दुरितानां का कथा मानवानां सभुवि सुकृतकर्तुर्वाञ्छिता वाप्ति हेतु जयति विदित यागस तीर्थराज प्रयाग श्रुति प्रमाणम स्मृतय प्रमाणम पुराणमप्यत्र परम प्रमाणम यत्रास्ति गंगा यमुना प्रमाणम सतीर्थराजो जयति प्रयाग न यत्र योगा चरण प्रतीक्षा न यत्र यज्ञ ष्टिविशिष्ट दीक्षा न तारक ज्ञान गुरोरपेक्षा सतीर्थराजो जयति प्रयाग चीरम निवासम न समीक्षते यो ह्युदारचित्तः प्रददाति क्रमात् यः कल्पितार्थाश्च ददाति पुंस सतीर्थराजो जयति प्रयाग यत्राप्लुतानां नयमो नियन्ता यत्र स्थितानां सुगति प्रदाता यत्राश्रितानां मृतप्रदाता सतीर्थराजो जयति प्रयाग पुर्यः सप्त प्रसिद्धलोका प्रसिद्धा प्रतिवचनकरी तीर्थराजस्य नार्यो नैकट्यान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम् शेयं राज्ञी प्रधाना प्रियवचनकरी मुक्तिदानेन युक्ता येन ब्रह्मांड मध्ये सजयति सुतरां तीर्थराज प्रयाग तीर्थावली यस्य तु कंठभागे दानावली बलगति पादमूले व्रतावली दक्षिण पादमूले सतीर्थराजो जयति प्रयाग आज्ञापि यज्ञा प्रभवोपि यज्ञा सप्तर्षि सिद्धा सुकृतान्निभिज्ञा विज्ञापयन्तः सततं हि काले सतीर्थराजो जयति प्रयाग सीतासिते यत्र तरंगचामरे नद्यो विभाते मुनिभानुकन्यके लीलातपत्रं वट एव साक्षात् सतीर्थराजो जयति प्रयाग तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वतः सततं भक्त्या वाञ्छितं फलमाप्नुयात् इति श्री मत्स्य पुराणे प्रयागराजाष्टकं सम्पूर्णम्।